अतः ॐ रुद्र नमस्ते रुद्रमण्यभूतोतरिकवे नमः बाहुव्यामुतते नमः जातिरुद्रशिवातनूरगौरापापकासिनीतयानुस्तन्वा सन्तमया गिरिसन्तापि चाकसिः जामि गङ्गिरिसन्तस्ते विरस्तवे शिवाङ्कृतां कुरु मायिगोषिः पुरुघं जगत्ता शिवे नव च सात्वा गिरिसचावदामसि जथा नः सर्वमि जगतै स्म गो सुमना असत्तम् अद्यपोचदिवक्ता प्रथम दिश्रवाी सर्वासी धन्योधरा ची परा शुभस्तापुर चेचन गुरक्षता सहस्रशो वैकाग महेयसौसपतिलग्रीव विलोता उतई नोप्रिश्न धृश नुदारज सदृषो मृणयाति नमोस्तु नीलग्रीवाय सहस्राक्षक्ष जे सामो हंसेभ्यो करन्नम प्रम्च नो व्यो राज जसते यस्ते गवह पराता भगवो पपा विजंदन हो कपर्दिनो विशल्यो वाण वामुता ने सन्य जाते ही तिरिमी दुष्टमास्ते वो अते ते आस्वान सुत परिते धन्वनो ए तिरस्मरन उत्तव शता तुजेकति स्तवारे अवते तरुष्टगूं सास्राक्ष सते निशिरिजशल्यानामुखाशिवो नः सुमनाव नमस्तायुधाया न तथा विष्णवैवाभ्यामुतधे नमो वायन्तवधन्वने मानो मान्तमुतमानोर्वकं मानम्नोक्षितं मानोपधिः पितरं मोतमातरं मानः प्रियस्तन्दोद्रीरिकः मानस्तोकेतनयेमानायिकिमानो गोकुमानस्वीकुरीका मानो गोकुमानस्वे मानो वीरानुद्रवामिनो बीभिन्तः सदमित्त्वा